हरि ओं श्री गुरुभ्यो नमः। श्री सीतालक्ष्मण भरत शत्रुघ्नानमसमेत श्रीरामचंद्र स्वामिने नमः। श्रीमद् वाल्मीकि रामायणं सुन्दरकाण्डम् एकषष्टितम सर्ग मधुवनभङ्गः। ततो जाम्बवदो वाक्यम् अगृह्णन्त वनौकसः अङ्गदप्रमुखा वीरा हनुमांश्च महाकविः प्रीतिमन्दस्त सर्वे वायुपुत्रपुरःसराः महेन्द्राद्रिं परित्यज्य पुप्लो प्लवगर्षभाः मेरुमन्दरसङ्काशा मत्ता इव महागजाः चादयन् दैवाकाशं महाकाया महाबलाः सभाज्यमानं भूतेष्टम् आत्मवन्दं महाबलं हनुमन्दं महावेगं वहन्त इव दृष्टिभिः राघवे चार्थनिवृत्तिं कर्तुं च परमं यशः समाधाय समृद्धार्ताः कर्मसिद्धिभिरुन्नताः प्रियाख्यानपरा सर्वे युद्धाभिनन्दिनः सर्वे रामप्रतीकारे निश्चितार्था मनस्विनः प्लवमानाक्षमाप्नुत्य ततस्ते काननौकसः नन्दनोपममासेदुर्वनं द्रुमलतायुधम् यत्तन्मधुवनं नाम सुग्रीवस्याभिरक्षितम् अदृश्यं सर्वभूतानां सर्वभूतमनोहरं यद्रक्षति महावीर्यः सदा दरिमुखः कविः मातुला कविमुख्यस्य सुग्रीवस्य महात्मनः ते तद्वनमुपागम्य बभूव परमोत्कटाः वानरा वानरेन्द्रस्य मनःकान्दं महावनं ततस्ते वानरा हृष्टा दृष्ट्वा मधुवनं महत् कुमारमभ्ययाचन्त मधूनि मधुपिङ्गलाः ततः कुमारस्तान् वृद्धान् जाम्बवत् प्रमुखान् कवीन् अनुमान्य ददौ तेषां निसर्गं मधुभक्षणे ततश्चानुमता सर्वे सम्प्रहृष्टा वनौकसः मुदितास्तत्ततः केचित् प्रनृत्योऽन्दो भवस्ततः गायन्ति केचित् प्रणमन्ति केचित् नृत्यन्ति केचित् प्रहसन्ति केचित् पतन्ति केचित् विरचन्ति केचित् प्लवन्ति केचित् प्रलभन्ति केचित् परस्परं केचिदुपाश्रयन्ते परस्परं केचिदुपाक्रमन्ते परस्परं केचिदुब्रुवन्ते परस्परं केचिदुपारमन्ते द्रुमाद्रुमं केचिदभिद्रवन्ते क्षितो नगाग्रान् निपतन्ति केचित् महीतलात् केचिदुत्तीर्णवेगा महाद्रुमाग्राण्यभिसम्पतन्ति गायन्दमन्य प्रहसन्नुवैरी हसन्दमन्य प्ररुदन्नुवैरी रुदन्दमन्य प्रणुदन्नुवैरी नुदन्दमन्य प्रणदन्नुवैरी समाकुलं तत्कविसैन्यमासीन् मधुप्रभानोत्कटसत्त्वचेष्टम् न चात्र कश्चिन्न बभूव मत्तो न चात्र कश्चिन्न बभूव तृप्तः ततो वनं तत्परिभक्ष्यमाणं ध्रुवांश्च विध्वंसितपत्रपुष्पान् समीक्ष्य कोपाद्धतिवक्त्रनामा निवारयामास कवींस्तान् स तैः प्रवृद्धैः परिभस्यमानो वनस्य गोप्ता हरिवीरवृद्धः चकार भूयो मतिमुग्रतेजाः वनस्य रक्षां प्रति वानरेभ्यः उवाच कंसित् परुषाणि दृष्टः आसक्तमन्यांश्च तलेर्जघानां
समेत्य कैश्चित् कलहं चकार तथैव साम्नोपजगाम कंश्चित् स तैर्मदा सम्परिवार्य वाक्यैर्बलाच्च तेन प्रतिवार्यमाणैः प्रदर्शितस्त्यक्तभयैः समेत्य प्रदृश्यते चाप्यनवीक्ष्य दोषम् नखैस्तु दन्दो दशनैर्दशन्तः तलैश्च समापयन्तः मदात् कविं तं कपयः समग्रा महावनं निर्विषयं च चक्रुः इति श्रीमद् रामायणे सुन्दरकाण्डे एकषष्टितमः सर्गः। हरे राम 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 हरे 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 कृष्ण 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 हरे हरे सर्वं श्रीकृष्णार्पणमस्तु।